श्रीगणेशाय नमः मम जन्मराशेः सकाशात् हे पीडा परिहारार्थम् एकादश स्थानवत शनैश्चर देवता देवतारीत्यरथं ॐ शनैश्चराय नमः इत्यनेन नाममन्त्रेण जपाख्यं कर्म करिष्ये शनैश्वराय नमः अङ्गुष्ठाभ्यां नमः ऋदयाय नमः शनैश्वराय नमः तर्जनीभ्यां नमः शिरसे स्वाहा शनैश्वराय नमः मध्यमाभ्यां नमः शिखायै वषट् शनैश्चय नमः अनामिकाभ्यां नमः कवचाय हुं नमः कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वौषाट् शनैश्चराय नमः करतलकरपृष्ठाभ्यां नमः अस्त्राय पट नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम् शन सराय नम ऊने शन सराय नम शनो शनै सराय नम शराय नम शन सराय नम शराय नमो शनै सराय नम श्वराय नम शन सराय नम श्वराय नमो शनै सराय नम श्वराय नमो शनै सरा यन महाषधेश्वराय न महा नमः ॐ महषेश्वराय नमः महा शनेश्वराय न महाषधेश्वराय न महा ॐ शनैश्चराय नमः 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 शनैश्चराय नमः ॐ शनैश्चराय नमः ॐ शनैश्चराय नमः ॐ शनैश्चराय नमः शनैश्चराय नमः ॐ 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 शनैश्चराय नमः शनैस्तराय नमः शनेश्वराय नमः

शनैश्चराय नमः शनैश्चराय नमः ॐ शनैश्चराय नमः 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 ॐ शनैश्चराय नमः शनैस्तराय नमःश्वराय